श्री श्री नृसिंह कवचम नृसिंह कवचम बक्ष्ये प्रह्लादेनोदितं पुरा सर्वरक्षाकरं पुण्यं सर्वोपद्रवनाशनं सर्वसंपत्करं चैव स्वर्गमोक्षप्रदायकं ध्यात्वा नृसिंहं देवेशं हेमसिंहासनस्थितं बिभ्रितस्यं त्रिनायनं शरद इन्दुसमप्रभं लक्ष्म्यालिंगित वामंगं विभूतिभिर उपाश्रितं चतुर्भुजं कुमलांगं स्वर्णकुंडलशोभितं सरोजशोभितरश्कं रत्नकेयूरमुद्रितं तप्तकांचनसंकाशं पीतनिर्मलबाषनं इंद्रादिसुरमौलिष्ठः स्फुरमाणिक्यदीप्तिभिः विराजितपदद्वन्द्वं शंखचक्रदिहेतिभिः गुरुत्मता च विनयात् स्तुवमानं मुदान्वितं स्वारितकमलसंभाषं कृत्वा तु कवचं पथेत् नृसिंहो मे शिरः पातु लोकरक्षात्मसंभवः सर्वगोपीस्तम्भवासः फलं मे रक्षतु ध्वनिं नृसिंहो मे दृशो पातु सुमसूर्याग्निलोचनः स्मृतिं मे पातु नृहरिः मुनिवर्यस्तुतिप्रियः नाशं मे सिंह नाशस्तु मुखं लक्ष्मीमुखप्रियः सर्वविद्याधिपः पातु नृसिंहोरसनां मम भक्तं पात्विन्दुवदनं सदा प्रह्लादवन्दितः नृसिंहः पातु मे कण्ठं स्कन्दौ भूभारनान्तकृत् दिव्यास्त्रशोभितभुजो नृसिंहः पातु मे भुजौ करौ मे देववरदो नृसिंहः पातु सर्वतः हृदयं योगिसाध्यश्च निवासं पातु मे हरिः मध्यं पातु हिरण्याक्ष्य वक्षः कुक्षिविदारणः नाभिं मे पातु नृहरिः स्वनाभिब्रह्मसंस्तुतः ब्रह्माण्डकोटयः कट्यां यस्यासौ पातु मे कोटिं गुह्यं मे पातु गुह्यानां मन्त्राणां गुह्यरूपधृक् उरुमनुभवः पातु जानुनि नररूपधृक् जङ्घे पातु धराभार हर्ता योऽसौ नृकेसरी सुरराज्यप्रदः पातु पादौ मे नृहरीश्वरः सहस्रशीर्षा पुरुषः पातु मे सर्वशस्तनुं महुग्रहपूर्वतः पातु महावीराग्रजोऽग्नितः महाविष्णुः दक्षिणेतु महाज्वालास्तु नैऋतौ पश्चिमे पातु सर्वेषु दिशि मे सर्वतो मुखः नृसिंहः पातु वाय अभ्यां सौम्यं भूषणविग्रहः ईशान्यं पातु भद्रो मे सर्वमङ्गलदायकः संसारभयतः पातु मृत्युर्मृत्युर्नृकेसरी इदं नृसिंहकवचं प्रह्लादमुखमण्डितं भक्तिमान् यः पथि नित्यं सर्वपापैः प्रमुच्यते पुत्रबान्धनवान् लोके दीर्घायुरुपजायते यम् इयं कमयते कमं तं तं प्राप्नोति असंशयं सर्वत्र जयम् आप्नोति सर्वत्र विजयी भवेत् भूमि अन्तरिक्षं दिव्यानां ग्रहाणां विनिवारणं वृश्चिकोरगसंभूत विषापहरणं परं ब्रह्मराक्षसयक्षानां दुरुत्सारणकारणं घूर्जे वातलपत्रे वा कवचं लिखितं शुभं करमूले धृतं येन सिद्ध्येयूह कर्मसिद्धयः देवासुरमनुष्येषु स्वं स्वमेव जयं लभेत् एकसन्ध्यं त्रिसन्ध्यं वा यः पठेन्नियतो नरः सर्वमङ्गलमङ्गल्यं भुक्तिं मुक्तिं च विन्दति द्वात्रिंशतिसहस्राणि पठेत् शुद्धात्मनं नृणं कवचस्यास्य मन्त्रस्य मन्त्रसिद्धिः प्रजायते अनेन मन्त्रराजेन कृत्वा भस्माभिमन्त्रणं तिलकं विन्यसेद् यस्तु तस्य ग्रहभयं हरेत्
त्रिभारं जपमानस तुदत्तं वार्यभिमन्त्र्य च प्राशयत् यो नरो मन्त्रं नृसिंह ध्यानम् आचरेत् तस्य रोगाः प्रणश्यन्ति ये च स्युः कक्षि सम्भवः किमत्र बहुनुक्तेन नृसिंह सदृशो भवेत् मनसा चिन्तितं यत्तु स तच्छाप्नुत स्वंशयम् गर्जन्तं गर्जयन्तं निजभुज पतलं स्फुटयन्तं हटन्तं रूपन्तं तपयन्तं दिवि भुवि दितिजं क्षेपयन्तं क्षिपन्तं क्रन्दन्तं रुषयन्तं दिशि दिशि सततं संहरन्तं भरन्तं वीक्षन्तं घूर्णयन्तं करनिकर शतुर्दिव्यसिंहं नमामि। इति श्रीब्रह्मण्डपुराणे प्रह्लादोक्तं श्रीनृसिंहकवचं सम्पूर्णम्।